सरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। हरि ओम्। श्रीकृष्णपरब्रह्मणे नमः। श्रीसद्गुरुपरब्रह्मणे नमः। श्रीमद्भगवद्गीता द्वादशोऽध्यायः। हरि ओम्। भक्तियोगः। अर्जुन उवाच एवं सतयुक्ताये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मोहिततमा मताः। हरिः ओम्। श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता तृतीयोऽध्यायः। कर्मयोगः। अर्जुन उवाच जायसे चेत् कर्मणास्ते मता बुद्धिर्जनार्दन ता किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भः नैष्कर्म्यं पुरुषो स्मृते न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कच्चित् क्षणमपि जातु तिष्ठच्च कर्म कृतो कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्इन्द्रियाणि मनसा नियम्य रभते अर्जुन कर्मेन्द्रियैः कर्मयोगमसक्तः स विशिष्यते। नीतं कुरु कर्मत्वं कर्मज्ञायो ह्यकर्मणः शरीरयात्रापि च ते न प्रियसिद्ध्येत कर्मणः यज्ञाद्धत्करणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदतं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञः प्रजास्वाष्ट्या पुरोवाच प्रजापतिः अनेन प्रसवेष्वद्वा मेषवो श्रेष्ठका बधुको देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्यथ इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तद्दत्तान् प्रदायैभ्यो यो भूत्यस्तेन एव सः यज्ञशिष्टाशनाः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वोऽहं पापा ये पचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति तपर्जन्यो यज्ञकर्मसमोद्भवः कर्म ब्रह्मोद्भवं वेद्ये ब्रह्माक्षरसमोद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति ह्यः आखायुरिन्द्रियाराभो मोघं पार्थ स जीवति यस्मात् परतिरेव स्यादात्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृते नादो न कृते नेह कश्चन न चास्य सर्वभूतेषु न कच्चिदर्धव्यपाश्रयः तस्मासक्तः सततं कार्यं कर्म समाचर अशक्तो ह्यचरन् कर्म परमाप्नोति पूर्णमेव संसिद्धिमास्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यज्ञदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्तयेव च कर्मणि यदि ह्यहं न वाक्तेयं जातो कर्मण्यतान्द्रितः मम वर्त्मानुवर्तन्ते मनुष्यः पार्थ सर्वशः उच्चीते युरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्तस्य मुपहन्यामि मा प्रजाः विद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्ता चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेदज्ञानां कर्मसङ्गिनां
जोषे सर्वकर्माणि विद्यान्युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सार्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित् महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचारयेत् कर्माणि सन्न्यस्याध्यात्मचेतसा निरासेर्नर्ममो भूत्वा युज्यस्व व्यगताज्वरः ये मे मतमिदं नेत्यामनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढां तान् विद्य नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेश्च न वानपि प्रकृतिं यान्ति भूतानि न ग्रहे किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्दिनौ धर्मो विगुणः परधर्मात् सनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वाष्णेय बलादेव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विज्येनमिह वैरिणं धूमेनाव्रीते वह्निर्यथा दर्शोर्मनेन च यदोल्पेनावृतो गर्भस्तदा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा रूपेण कौन्तेय दुष्पेरेणानलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतद्विमोहयत्येष ज्ञानमावृत्य देहिनं तस्मात् स्वमिदमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं व्रजह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परण्याहुरिन्द्रियेभ्यः परं मनः न मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्या संस्तभ्य आत्मानमात्मनः जहि शत्रुं महाबाहो कामरूपं दुरासदम् हरि ओं श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः हरिः ओम्।